कार्यशालायां स्वागतम्। वेदविज्ञान गुरुकुलपक्षतः वेदविज्ञानशोधसंस्थानपक्षतः च अनेके कार्यक्रमाः सञ्चाल्यमानाः वर्तन्ते। तत्र अयम् अन्यतमः कार्यक्रमः सारस्वतग्रन्थाध्ययनमाला इति। एतस्यां सारस्वतग्रन्थाध्ययनमालायां षष्ठं कुसुमं वर्तते सिद्धान्तबिन्दुः इति। सिद्धान्तबिन्दु कार्यशालायाम् एवं विशेषोपन्यासः आयोजितः वर्तते। तत्र विशेषोपन्यासं कर्तुम् इह समागताः वर्तन्ते डॉक्टर नागराज भट्टाः। एते वेदविज्ञानगुरुकुले एव अध्ययनं कृत्वा महामहोपाध्यायानां शेषाचलशर्मणां निकटे चित्सुखी इत्यादि ग्रन्थान् अधीतवन्तः सन्ति। भुवनगिरि अनन्तशर्मणां निकटे भुवनगिरि अनन्तशर्माचार्याणां निकटे सिद्धान्तलेशसंग्रहग्रन्थम् अधीतवन्तः सन्ति। एवं धरणीधरन् आचार्याणां निकटे विद्यावारिधिं च समापितवन्तः सन्ति। ततः रामकृष्ण मिशन विवेकानंद एजुकेशनल एंड रिसर्च इंस्टीट्यूट मध्ये असिस्टेंट प्रोफेसर रूपेण कार्यं कृत्वा अधुना तिरुपति विश्वविद्यालये एते असोसिएट प्रोफेसर रूपेण अद्वैत वेदांत विभागे कार्यं कुर्वाणाः सन्ति। अद्य अस्यां सारस्वत ग्रंथाध्ययनमालायाम् एते सिद्धान्तबिन्दु ग्रन्थस्य प्रथम श्लोकार्थ विमर्शः इति विषयमादाय विशेषोपन्यासं कर्तुम् इह समागताः सन्ति। आदौ मङ्गलाचरणं भविष्यति, ततः उत्तरं व्याख्यानं भवति। सर्वेपि वयं सश्रद्धम् इह भागं गृह्णीमः इति प्रार्थये। आरम्भः कर्तुं शक्यते वा? आचार्य मङ्गलं भवति च मङ्गलानन्तरं। आम्। अधुना मङ्गलाचरणं भविष्यति।
परमदयातन शुभकार्या श्रीगौरी सुत मङ्गलं गणराया मङ्गलं गणराया मङ्गलं गणराया। अधुना आचार्यान् प्रार्थये इह विशेषोपन्यासं कुर्वन्तु इति। श्रूयते खलु मम ध्वनिः? आमाचार्य। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रीशङ्कराचार्यनवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्रश्रवणालसानां बोधाय कुर्वे कमपि प्रयत्नं कमपि प्रबन्धम्। नमः सभायै वेदविज्ञानगुरुकुलस्य वेदविज्ञानशोधमन्दिरस्य च प्राचार्यान् तत्रत्यान् सर्वान् आचार्यान् छात्रान् शोधच्छात्रान् कार्यशालायाम् उपस्थितान् सर्वान् छात्रान् प्रणिपत्य सिद्धांत बिन्दोः प्रथमश्लोकार्थः वक्तव्यः इति अहम् इतः प्रवर्ते। दर्शनेषु वेदान्तदर्शनम् अत्यन्तं दर्शनीयतमम् इति सर्वे वयम् इह जानीमः। परमपुरुषार्थश्च मोक्षः। तादृश परमपुरुषार्थभूत मोक्षस्य उपाय समर्पणद्वारा वेदान्तदर्शनं दर्शनेषु दर्शनीयतमम् अस्ति इति ज्ञातुं शक्यते। तत्र मोक्षो नाम प्रकरणग्रन्थेषु अभिहितमेव अस्ति। अविद्यानिवृत्तिः परमानंद अवाप्तिः इति। अविद्यानिवृत्त्युपलक्षित परब्रह्मानंद अवाप्तिरेव मोक्षः इति वक्तुं शक्यते। तादृशस्य परमस्य पुरुषार्थस्य उपाय प्रदर्शनार्थमेव वेदान्ताः आरब्धाः इति बोद्धव्यम्। पुरुषार्थ उपाय प्रदर्शनद्वारा वेदांत दर्शनं मुमुक्षून् उपकरोति। तत्र मोक्षस्य परमः उपायः परमं साधनं किमिति विवक्षायां जिज्ञासायां आत्मस्वरूपज्ञानमेव परमः उपायः इति वक्तुं शक्यते। आत्मा च कीदृशः इति जिज्ञासा भवति। स च आत्मा न अत्यन्तम् अप्रसिद्धः। अहं प्रत्यय विषयतया सर्वेषाम् आत्मा गोचरः एव अस्ति। न हि आत्मा नाम कस्यचित् अप्रसिद्धो भवति इति भाष्यकाराः वदन्ति। अतः
आत्मा सर्वथा अप्रसिद्धोऽपि नास्ति, सर्वथा शुद्धस्वरूपेण विज्ञातोऽपि नास्ति। तस्मात् तादृशे एव आत्मनि जिज्ञासा भवति इत्यतः आत्मस्वरूपं प्रत्यगात्मस्वरूपं निर्णेतुमेव तत्र आदिमः सिद्धान्तबिन्दोः आदिमः श्लोकः आरब्धः। त्वं पदार्थ विवेकः एव अस्य श्लोकस्य तात्पर्यम्। तत्र सिद्धान्तबिन्दोः कार्यशाला प्रवर्तमाना अस्ति इत्यतः भवन्तः सर्वेपि अत्र प्रतिदिनं पठन्तः सन्ति। तत्र सिद्धान्तबिन्दुविषये अपि भवद्भिः अवगतम् अस्ति इति मत्वा अहं साक्षादेव श्लोकार्थं वक्तुं प्रवृत्तः। सिद्धान्तबिन्दुः इति ग्रन्थः व्याख्यारूपः कश्चित् प्रकरणग्रन्थः, दशश्लोकी इति पद्यमयः ग्रन्थः भगवत्पादैः शङ्कराचार्यैः विरचितः अस्ति। तादृश श्लोकमय ग्रन्थस्य व्याख्यारूपः ग्रन्थः भवति सिद्धान्तबिन्दुः इति। सिद्धान्तबिन्दुः मधुसूदन स्वामिभिः विरचितः इति ज्ञातमेव अस्ति। यद्यपि अयं श्लोकरूपः ग्रन्थः अत्यन्तं लघुकायः, 10 एव श्लोकाः सन्ति अत्र, किन्तु अत्यन्तं गहनः अपि वर्तते। अतः एव अस्य ग्रन्थस्य बहूनि व्याख्यानानि अद्यत्वे उपलभ्यन्ते। तत्र ब्रह्मानन्दस्वामिभिः विरचिता न्यायरत्नावली इति व्याख्या अत्यन्तं प्रसिद्धा। तस्याः अपि न्यायरत्नावली प्रदीपिका इति काचित् व्याख्या वरीवर्ति। एवमेव तत्त्वविवेकः इति पूर्णानन्द विरचितः व्याख्याविशेषः उपलभ्यते। बिन्दुसन्दीपनम् इति व्याख्या अपि पुरुषोत्तम विरचिता भवति। इयं व्याख्या अत्यन्तं लघ्वी, पठितॄणां छात्राणां कृते अत्यन्तं सरलतया ग्रन्थार्थं निरूपयति। तत्र नवीना काचित् व्याख्या अपि उपलभ्यते, वासुदेव अभ्यङ्कर विरचिता बिन्दुप्रपातः इति। आन्ध्रदेशीयेन रामराय कविना विरचितः व्याख्याविशेषः अपि अस्ति, सिद्धान्तसिन्धुः इति। एवं नाना व्याख्याः सिद्धान्तबिन्दोः वर्तन्ते इति तु अस्य ग्रन्थस्य माहात्म्यं दर्शयति। अत्र भाष्यकाराणां शङ्कराचार्याणां प्रस्थानत्रयभाष्यं यद्वर्तते तस्य स्तुतये किञ्चित् विशेषणं प्रयुज्यते, प्रसन्नगम्भीरम् इति। तथैव सिद्धान्तबिन्दुः पुनश्च दशश्लोकी ग्रन्थश्च
अत्यन्तं प्रसन्नः सरलतया भाति, किन्तु अत्यन्तं गहनोऽपि वर्तते। यदि आपाततः शब्दार्थः अवलोक्यते सर्वेषां अर्थावगमनं भवति। यथा न भूमिः न तोयं न तेजः न वायुः न खं नेन्द्रियं वा न तेषां समूहः। प्रायः सर्वेपि इमां पङ्क्तिम् अवगच्छन्ति, किन्तु अत्रैव यदि विचार्यते तदा चार्वाकादि दर्शनानां नास्तिकदर्शनानाम् अन्येषाञ्च शून्यवादिनां दर्शन तत्त्वम् अवगन्तव्यं भवति। तत्र मया इदानीं विषयं प्रत्येव साक्षात् आगम्यते। अनेके विषयाः सन्ति, अल्पश्च कालः वर्तते। मया आदौ एव प्रतिज्ञातं त्वं पदार्थनिर्णयाय एव प्रथमः श्लोकः आरब्धः इति। ग्रन्थकारैरपि आदौ इदमेव श्लोकस्य भूमिकायाम् इदमेव भणितम्। सामान्यतो अहं प्रत्यय सिद्धे चिदात्मनि वादि विप्रतिपत्तिभिः संदिग्धे अहं प्रत्ययस्य आलम्बन विशेष निर्णयाय आह भगवान् आचार्यः इति। तर्हि अहं प्रत्यय विषय विशेष निर्णयाय एव अयं श्लोकः आरब्धः इति अवगन्तव्यम्। तत्र अहं पदार्थः संदिग्धः वर्तते। दार्शनिकैः अहं पदार्थः नानारूपेण व्याख्यातः। भौतिकवादिनः चार्वाकाः भूतात्मवादिनः देहात्मवादिनः देहः एव आत्मा इति वर्णयन्ति। चतुर्णां भूतानां परिणामः एव देहः, सः देहः एव आत्मा, देहातिरिक्तः कश्चित् चेतनाख्यः इति न वर्तते इति तेषां मतम्। तन्मतम् आदौ व्याख्या ग्रन्थकर्ता खण्डयति। तत्र श्लोकमहं पठामि। न भूमिः न तोयं न तेजः न वायुः न खं नेन्द्रियं वा न वा तेषां समूहः अनैकान्तिकत्वात् सुषुप्त्यैकसिद्धः तदेकोऽवशिष्टः शिवः केवलोऽहम्। अन्तिमपादे सिद्धान्तिभिः विवक्षितलक्षणम् एव प्रोक्तम्। आत्मा नाम केवलः अर्थात् निर्धर्मकः शिवः परमानंद बोधस्वभावः अद्वितीयः एकः इति पदेन अद्वितीयः इत्युक्तम्। सर्वप्रमाण अबाध्यः सच्चिदानंद स्वरूपः इति अन्तिमपादस्य भावार्थः भवति। तादृशः सच्चिदानंद स्वरूप विग्रहः एव प्रत्यगर्थः भवतु इति वेदान्तिनां मतम्। किन्तु पूर्वपक्षिणः अर्थात् अन्ये ये दार्शनिकाः वदन्ति भवन्ति तेषां मतमपि किञ्चित् परीक्षणीयम्। स्वपक्षस्थापनमात्रेण स्वपक्षः स्थापितः मण्डितः न भवति, परपक्षस्यापि परीक्षणं कर्तव्यमस्ति। तदर्थं प्रथमपङ्क्तौ श्लोककर्ता
भगवान् शङ्कराचार्यः चार्वाकादिमतं निराकरोति, न भूमिः न तोयम् इत्यादिना। तत्र भूतात्मवादः निराकृतो भवति। तैः संघातः कश्चित् अर्थात् अवयवी कश्चित् अवयवातिरिक्तः अवयवी नाङ्गीकृतः इत्यतः एकैकस्य एव भूतस्य निराकरणेन भूतचतुष्टयपरिणामरूपः देहः आत्मा न भवति इति व्याख्यातं भवति। तस्मात् एकैकस्यैव भूतस्य निराकरणं विहितम् इति बोद्धव्यम्। अवयवातिरिक्तः अवयवी कश्चिद् वर्तते इति स्वीकारपक्षे चार्वाकादि मते बहवः दोषाः सम्भवन्ति। चार्वाकपक्षे चत्वारि एव तत्त्वानि अङ्गीकृतानि। आकाशं विहाय भूतचतुष्टयम् एव तत्त्वेन स्वीकृतम्। आकाशः न तत्त्वम्। इत्थञ्च एकैकस्य भूतस्य निराकरणेन देहः निराकृतः कथं भवति इति जिज्ञासा भवति। चार्वाकपक्षे देहो नाम भूतचतुष्टयात् अतिरिक्तः अवयवी कश्चित् इति न उच्यते। चतुर्णां भूतानां परिणामः एव देहः इत्युच्यते। तस्मात् एकैकस्य भूतस्य निराकरणे जाते देहः निराकृतो भवति। तत्र भूतचतुष्टयमेव तत्त्वम् इति तेषां मतम्। यदि अवयवातिरिक्तस्य अवयविनः अङ्गीकारे संयोगादिसम्बन्धः अङ्गीकर्तव्यो भवति। चतुर्णां भूतानां संयोगात् वा समवायाद् वा येन केनचित् सम्बन्धेन अवयवी देहः अङ्गीकर्तव्यः इति यदि उच्येत तर्हि भूतचतुष्टयात् अतिरिक्तं किञ्चित् पञ्चमं तत्त्वम् अङ्गीकृतं स्यात्। इदञ्च चार्वाकमते अनिष्टम्। अतः चार्वाकाः वदन्ति भूतानां चतुर्णां परिणामः एव देहः इति। अतः अत्र भगवत्पादैः एकैकस्यैव भूतस्य निराकरणे यत्नः कृतः। न भूमिः न तोयं न तेजः न वायुः इति इत्यत्र सर्वत्रापि नयः सम्बन्धः वक्तव्यः। तत्र हेतुः वक्तव्यः अनैकान्तिकत्वात्। द्वितीयपादे विद्यमानं पदं हेतुवचनम् अनैकान्तिकत्वात्। अनैकान्तिकत्वं नाम व्यभिचारित्वम् इत्यर्थः। व्यभिचारो नाम विनाशः। भूतानां चतुर्णामपि विनाशित्वम् अनुभूयते, अनुभवसिद्धमस्ति। तस्मात् भूतचतुष्टयपरिणामः एव देहः। देहः एव यदि आत्मा स्यात् आत्मा अपि परिणमते, आत्मा अपि व्यभिचरति, विनश्यति इति दोषापत्तिः। तस्मात् भूतपरिणामः देहः इति नाङ्गीक्रियते। भूतपरिणामः देहः स च देहः एव आत्मा इति नाङ्गीक्रियते इति वक्तव्यम्। अग्रे अहं गच्छामि। एते विषयाः भवद्भिः ज्ञाताः इति मन्ये। नखम् इत्यनेन आकाशस्यापि निराकरणं कर्तव्यमेव। यतोहि
आकाशः न सत्, आकाशः असत् पदार्थः चार्वाकाणां मतानुसारम्। अतः देहोपादानत्वं तस्य न भवति इत्युक्तम्। यद्यपि सिद्धान्तमते वेदान्तिनां मते आकाशः कश्चित् भावपदार्थः, आकाशः सावयवपदार्थः एव, आकाशः उत्पद्यते एव, आकाशस्य देहोपादानत्वं च अस्ति। आत्मन आकाशसम्भूतः इत्यादि वचनात् आकाशः आत्मनः सकाशात् उत्पद्यमानम् आद्यं भूतम्। यद्यपि इदं सिद्धान्तिभिः अङ्गीक्रियेत, किन्तु चार्वाकमते आकाशः अत्यन्तम् असत्पदार्थः इति कृत्वा आकाशस्य देहोपादानत्वं तैः न उच्यते। अथवा नखम् इत्यनेन अत्र शून्यवादस्यापि निराकरणं क्रियते इति व्याख्याकारैः उच्यते। खम् इत्यत्र शून्यम् इत्यर्थः स्वीकृतः। इत्थं न भूमिः न तोयं न तेजः न वायुः न खम् न इन्द्रियम्, इन्द्रियात्मवादः अपि अत्र निराक्रियते। भूतनिराकरणेनैव वस्तुतः भौतिकानां सर्वेषामपि निराकरणं सञ्जायते। वस्तुतः इन्द्रियाणि वा मनः वा प्राणः वा सर्वोऽपि पदार्थः भौतिकपदार्थः इति कृत्वा तेषां निराकरणं सञ्जायते, सञ्जातमेव अस्ति। अथापि अत्र विशेषतया इन्द्रियधर्माः अस्माभिः आत्मनि आरोप्य व्यवह्रियन्ते इत्यतः अत्र इन्द्रियाणां निराकरणे विशेषतया यत्नः विहितः। इन्द्रियात्मवादस्य निराकरणं न इन्द्रियम् अथवा न तेषां समूहः इत्यनेन इन्द्रियात्मवादः अपि निराकृतो भवति। द्वितीयपादम् अनैकान्तिकत्वम् इति सर्वत्रापि अस्य अन्वयः कर्तव्यः। प्रकृते अहम् अग्रे गच्छामि। अनैकान्तिकत्वात् सुषुप्त्यैकसिद्धः तदे सः एकः अवशिष्टः शिवः केवलः अहम् इत्यादिना। अत्र सुषुप्त्यैकसिद्धः इति पदमपि मुख्यमस्ति। सुषुप्तौ आत्मा स्वरूपतया भाति। सुषुप्तौ मन आद्युपाधयः सर्वे उपाधयः उपरताः सन्ति इत्यतः आत्मा स्वतः तत्र भाति, स्वतः प्रकाशते इत्युच्यते। अतः आत्मा सुषुप्तौ सिद्धः वर्तते। सुखमहम् अस्वाप्सं न किञ्चिदवेदिशम् इत्यादिना आत्मनः भानं तत्र भवति इत्युच्यते। तादृशः यः आत्मा वर्तते सः अपरिच्छिन्नः इति सिद्धान्तपक्षः अत्र उपस्थाप्यते द्वितीयपादे। अहं ग्रन्थे यद्वर्तते तत् किञ्चित् पठित्वा अग्रे गन्तुम् इच्छामि। त्रयः परिच्छेदाः भवन्ति सर्वेषां पदार्थानां। देशतः परिच्छेदः दृश्यते, कालतः परिच्छेदः दृश्यते, वस्तुतश्च परिच्छेदः दृश्यते। सर्वे च आविद्यकाः पदार्थाः देशकालवस्तुपरिच्छिन्नाः भवन्ति, तस्मात् बाध्यन्ते। आत्मा च देशकालवस्तुपरिच्छेदरहितो भवति। आत्मनः देशकालपरिच्छेदराहित्यात् घटादिवत् तस्य विनाशित्वं जडत्वं च
वक्तुं न शक्यते। घटादीनां प्रागभावो वा प्रध्वंसभावो वा वक्तुं शक्यः। प्रागभाव प्रध्वंसाभावयोः विषयत्वं घटादीनां पदार्थानां वक्तुं शक्यते, किन्तु आत्मा च नित्यः इति कृत्वा आत्मनि देशकालादिपरिच्छेदाः न भवन्ति इति साध्यते। ये च अनात्मपदार्थाः सन्ति ते जडाः, आत्मपदार्थस्तु स्वरूपतः अजडः। आत्मभिन्नस्य सर्वस्य जडत्वाच्च परिच्छिन्नत्वाच्च आत्मैव केवलः अद्वितीयः नित्यः अपरिच्छिन्नः इति साध्यते। पुनश्च आत्मनः अपि परिच्छेदसत्त्वे आत्मनः अपि परिच्छेद संभवे तस्यापि अन्यस्य तस्यापि वेद्यत्वात् तस्यापि जडत्वात् तस्यापि अन्यः कश्चित् ग्राहकः इति स्वीकर्तव्यं भवति। अतः यदि आत्मनः अपि कश्चित् अन्यः ग्राहकः इति स्वीक्रियते तर्हि अनवस्था प्रसंगः अनंत गौरव कल्पन रूप दोषः संभवति। अतः आत्मनः सर्वथा अपरिच्छिन्नत्वमेव वक्तव्यम् इति अत्र व्याख्यातारः मन्यन्ते। अन्यदपि अस्ति आत्मा अपरिच्छिन्नः इत्यत्र सर्वतः सर्वत्र आत्मा सत्त्वेन प्रतीयते। सर्वत्र सतः अनुगमः दृश्यते। सर्वत्र सत्त्वेन आत्मा प्रतीयते। आत्मनः सत्त्वप्रतीतिः अबाधिता अनुवर्तमाना दृश्यते। यदि परिच्छेदः आत्मनः स्यात्, येन केनचित् प्रकारेण आत्मनः परिच्छेदः यदि स्यात्, अबाधित सत्त्वप्रतीतिः सर्वत्र सत्त्वानुगमः न स्यात् इत्यपि हेतुः प्रदर्श्यते। सद्रूपस्य आत्मनः सर्वत्र अनुगमात्। एवं रूपेण आत्मा अधिष्ठानतया सर्वत्र भाति इति कृत्वा क्वापि अभाव प्रतियोगी न भवति। अभाव प्रतियोगिनः के भवन्ति? ये देशतः वा कालतः वा वस्तुतश्च वा परिच्छिद्यन्ते ते अभाव प्रतियोगिनः भवन्ति। अतः आत्मनः त्रिविध परिच्छेद राहित्यात् अभाव प्रतियोगित्वं नास्ति, अर्थात आत्मा नित्यः केवलः निर्धर्मकः इति साध्यते। अन्ते उक्तं तैः स्वप्रकाश बोधरूपे आत्मनि अद्वैते अपि अनिर्वचनीय अनाद्य विद्या कल्पिताः अनिर्वचनीयाः एव इति सिद्धान्त रहस्यम्। इमे देहादयः अनिर्वचनीयाः अनिर्वचनीय मायया अद्वितीये आत्मनि प्रकल्पिताः। अद्वितीये आत्मनि अविद्यया देहादयः कल्पिताः भवन्ति इति बोद्धव्यम्। अनिर्वचनीयत्वं च मायायाः उक्तं सन्नाप्यसन्नाप्युभयात्मिकानो सांगाप्यनंगाप्युभयात्मिकानो महाद्भुता निर्वचनीय रूपा इत्येवं रूपेण विवेकचूडामणौ प्रायः उच्यते।
तत्र आदिमः पादयो मुख्यः सन्नाप्य सन्नाप्युभयात्मिकानो इति। सा माया सत्त्वेनापि व्याख्यातुम् असत्त्वेनापि व्याख्यातुं निर्वक्तुं सदसद्भ्याञ्च निर्वक्तुम् अशक्या इति कृत्वा अनिर्वचनीया सा माया इत्युच्यते। अतः मायया कल्पिताः आरोपिताः पदार्थाः अपि अनिर्वचनीयाः एव भवन्ति, ते बाध्यन्ते। अनिर्वचनीयत्वादेव पदार्थाः सर्वे बाध्यन्ते। के पदार्थाः बाध्यन्ते? ये अनिर्वचनीयाः ते पदार्थाः बाध्यन्ते। अतः आत्मा च सत्त्वेन व्याख्यातुं बोद्धुं शक्यः। अबाधित सत्त्वं च आत्मनि भवति। वस्तुतः आत्मनि सत्त्वं भवति इत्यपेक्षया आत्मा एव सद्रूपः सत्स्वरूपः। आत्मनः अत्र बोधसौकर्याय मया एवमुच्यते, आत्मनः सत्स्वरूपं न कदापि बाध्यते। तस्मात् आत्मा अनिर्वचनीयः इति वक्तुं न शक्यते। अबाध्यः सः, यस्मात् सः अबाध्यः तस्मात् सः अधिष्ठानस्वरूपः भवति। अबाध्ये अधिष्ठानस्वरूपे अद्वितीये आत्मनि देहादयः ये अत्र निराकृताः आदिमपङ्क्त्या, ते देहादयः अनिर्वचनीय मायया कल्पिताः अनिर्वचनीयाः एव भवन्ति इत्यतः बाध्यन्ते इति कृत्वा आत्मा अनिर्वचनीयो न भवति। आत्मा स्वप्रकाशः बोधस्वरूपः इत्यपि अवगन्तव्यम्। अत्र सुषुप्तौ आत्मा सिद्धः अस्ति इति सुषुप्त्यैकसिद्धः इत्येन उच्यते। सुषुप्तौ साक्षिरूपेण सः आत्मा भवति। सुषुप्ति साक्षित्वात् तत्र आत्मनः बाधः नास्ति। जागृतावस्थायां स्वप्नावस्थायां च आत्मनः सत्त्वेन प्रतीतिरस्ति, सुषुप्तौ च आत्मनः सत्त्वेन प्रतीतिर्नास्ति खलु इति सन्देहः स्यात्। सुषुप्तावपि साक्षिप्रत्यक्षं तत्र अस्ति। सुषुप्ति साक्षित्वेन आत्मा वर्तते इत्यतः सुषुप्तौ अपि साक्षिवेद्यत्वं सुषुप्तिरेव साक्षिवेद्या इत्यतः कालत्रयेऽपि अव्यभिचारि रूपेण आत्मा अनुवर्तमानः अस्ति। आत्मनः प्रतीतिः अनुवर्तते। तस्मात् मातृमानमिति मेयानां व्यभिचारित्वेऽपि तद्भावाभाव साक्षिणः जागृतावस्थायां स्वप्नावस्थायां च त्रिपुटी भेदः प्रतीयते। स्पष्टरूपेण स्वप्नावस्थायां जागृतावस्थायां च त्रिपुटी भेदः प्रतीयते, किन्तु सुषुप्त्यवस्थायां यद्यपि त्रिपुटी भेदः न प्रतीयते, अथापि तत्साक्षिरूपः आत्मा वर्तते, अनुवर्तमानः एव वर्तते। अतः ग्रन्थकारैरुक्तं मातृमानमिति मेयानां व्यभिचारित्वे अपि तत्साक्षिरूपतया आत्मा सिद्धः वर्तते सुषुप्तौ इति सुषुप्तिविचारः अपि अत्र स्वीकृतः। वस्तुतः सुषुप्तिविचारः अग्रे व्याख्यास्यते अग्रिमेषु श्लोकेषु। अतः ग्रन्थकारेण अत्र सुषुप्तिविचारः नात्यन्तम् एव व्याख्यातः। जीवस्थस्य देहिनः आत्मनः जीवात्मनः क्षम्यतां देहस्थस्य देहिनः जीवात्मनः तिस्रः अवस्थाः भवन्ति। जागृतावस्था, स्वप्नावस्था, सुषुप्त्यवस्था चेति। यस्याम् अवस्थायाम् इंद्रियार्थ सन्निकर्षवशात् ज्ञानमुत्पद्यते सा अवस्था जागृतावस्था।
तत्र इन्द्रियैः अर्थोपलब्धिः जागरितम् इति लक्षणं सामान्यतया प्रकरणग्रन्थेषु उच्यते। इन्द्रियैः अर्थोपलब्धिः जागरितम् इति। जागरित संस्कार जागरित अनुभवाहित संस्कारजन्यः सविषयकः प्रत्ययः यत्र भवति सः स्वप्नः इति वक्तुं शक्यते। सुषुप्तौ च प्रायः उपाधयः सर्वेपि विलीनाः भवन्ति, उपरताः भवन्ति इत्यतः अज्ञानमात्रावशेषः तत्र भवति आत्मनः उपाधितया। तस्मात् तत्र साक्षिवेद्यत्वम् एव स्वीक्रियते। साक्षिवेद्यानुभवः कश्चित् भवति इति वक्तव्यं। यतः उत्थितस्य सुप्तोत्थितस्य सौषुप्ततमो बोधो भवेत् स्मृतिः सा चावबुद्धविषया अवबुद्धं तत्तदा तमः इति विद्यारण्यस्वामिनः वदन्ति। सुषुप्तितः उत्थितस्य पुरुषस्य कश्चित् स्मृतिविशेषः भवति। न किञ्चिदवेदिशम् अथवा सुखमहमस्वाप्सम् इत्येवम्। या स्मृतिः सा अनुभवपूर्विका इति नियमात् पूर्वत्रापि कश्चित् साक्षिवेद्यानुभवः सञ्जातः इति वक्तव्यम्। तस्मात् तत्रापि साक्षिवेद्यतया आत्मा वर्तते, सुषुप्ति साक्षितया आत्मा तत्र वर्तते इति अत्र ग्रन्थकारैः उक्तम्। तादृशः कश्चित् अत्र प्रमातृ साक्षितया कश्चित् प्रत्यगात्मा स्वीकृतः भवति। इत्थञ्च मातृ मान मेय साक्षितया कश्चित् आत्मा स्वीकृतः, शुद्धस्य आत्मनः न कश्चित् विशेषः वर्तते। अतः प्रमातृत्वमपि शुद्धे आत्मनि वक्तुं न शक्यते। शुद्धे आत्मनि प्रमातृत्वं यस्मात् साक्षात् वक्तुं न शक्यं, तस्मात् प्रमातृत्वं उपाधौ व्यवह्रियते। अतः एव ग्रन्थकारः अत्र अन्ते दर्पणादिवत् स्वच्छत्वेन चित्प्रतिबिम्बग्राहकत्वात् चित्तादात्म्य अध्यासाद्वा प्रमातृत्वम् अंतःकरणस्य भवतु इति वदति। प्रमातृत्वम् अंतःकरणस्य भवतु इति वदतः ग्रन्थकारस्य अयमाशयः शुद्धे आत्मनि साक्षिस्वरूपे शुद्धे आत्मनि प्रमातृत्वादि विशेषाः न वक्तव्याः इति। एतावता केवले अंतःकरणे प्रमातृत्वम् उच्यते वा इति चेत् तन्न। यतः प्रमातृत्वं चेतनधर्मः, अंतःकरणं च जडम् अचेतनं। तस्मात् अंतःकरणे प्रमातृत्वमुच्यते इत्यस्य भावः चित्प्रतिबिम्बित अंतःकरणे एव प्रमातृत्वं चित्तादात्म्य अध्यास घटित अंतःकरणे एव प्रमातृत्वमुच्यते इति बोद्धव्यम्। न वा केवलम् अंतःकरणे प्रमातृत्वमुच्यते, नापि शुद्धे प्रत्यगात्मनि साक्षिरूपे आत्मनि अंतःकरणत्वं प्रमातृत्वमुच्यते। चित्तादात्म्य अध्यास घटित अंतःकरणे एव प्रमातृत्वं भवतु इति ग्रन्थकाराणाम् आशयः अत्र स्फुटं प्रतिभाति। तत्र अस्मिन् संदर्भे एव निरूपस्य कथं प्रतिबिम्बो भवति, चितः प्रतिबिम्बः अंतःकरणे भवति वा न वा इत्यपि विषयः अत्र विचारितः। चितः प्रतिबिम्बः अंतःकरणे भवति,
निरूपस्यापि निरवयवस्य जपा कुसुम कुसुम रूपस्य यथा स्फटिके प्रतिबिम्बः भवति तद्वत् निरूपस्यापि निरवयवस्य आत्मनः प्रतिबिम्बः भवतु इति आशयः। अथवा आकाशस्य यथा जले प्रतिबिम्बो भवति तद्वत् निरूपस्य निरवयवस्य अंतःकरणादिषु उपाधिषु आत्मनः प्रतिबिम्बो भवतु इति आशयः। अत्र विषयः अत्र कथं निरूपस्य निरवयवस्य प्रतिबिम्बत्वम् इति विषयः सिद्धान्तलेशसङ्ग्रहादिषु विस्तरशः विचारितः, अत्रापि विचारितः वर्तते। तात्पर्यम् अन्ते उक्तं चाक्षुष प्रतिबिम्बम् एव रूपसापेक्षं भवति, अर्थात् चाक्षुष बिम्बस्य प्रतिबिम्बार्थं रूपापेक्षा भवतु इति अत्र नियमे नियमः उक्तः। तस्मात् यस्मात् आत्मा चाक्षुष बिम्बद्रव्यं नास्ति, बिम्बपदार्थः नास्ति, तस्मात् आत्मनः अंतःकरणादौ प्रतिबिम्बनार्थं रूपसापेक्षा नापेक्षते। तस्मात् निरूपस्य निरवयवस्य आकाशादेः यथा जलादौ प्रतिबिम्बः जपाकुसुम रूपस्य वा प्रतिबिम्बः तद्वत् आत्मनः अपि जलाद्युपादौ प्रतिबिम्बः इति सिद्धान्तः मण्डितः। तत्र रूपं रूपं प्रतिरूपो बभूव इति प्रसिद्धा श्रुतिः तत्र उदाहृता। रूपं रूपम् इति नाम प्रत्यन्तःकरणम् इत्यर्थः। रूपम् इति पदेन अत्र अन्तःकरणं स्वीकर्तव्यम्। एकैकस्मिन्नपि उपाधौ अन्तःकरणे आत्मा प्रतिबिम्बते, प्रतिरूपो बभूव, प्रतिबिम्बते इति अत्र साक्षात् श्रुतिप्रमाणमेव दर्शितम्। तत्र आभासवादः प्रतिबिम्बवादः तयोः भेदः अपि अनन्तरं तत्रैव प्रोक्तः। आभासवादः भवति वार्तिककाराणां प्रभृतीनां सुरेश्वराचार्याः आभासवादिनः इति प्रसिद्धाः। स्वरूपतः प्रतिबिम्बमेव तेऽपि वदन्ति, किन्तु प्रतिबिम्बस्य असत्वं मिथ्यात्वं ते वदन्ति इत्यतः आभासवादिनः इत्युच्यते। विवरणानुगाः ये आचार्याः भवन्ति ते प्रतिबिम्बवादिनः इत्युच्यन्ते। ते प्रतिबिम्बस्यापि स्वरूपतः सत्यत्वं वदन्ति इत्यतः तेषां प्रतिबिम्बवादः इति प्रसिद्धः। इत्थञ्च अत्र विचारसङ्गतिं यदि पश्यामः, कश्चित् अध्यासः क्वचित् भवति इति अत्र ज्ञायते। एवं रूपेण अध्यासविचारः अत्र आरब्धः। आत्मनि अनात्मनः अध्यासो भवति, अनात्मनि आत्मनः अध्यासो भवति। सः अध्यासः नैव शक्यः, यस्मात् आत्मा सर्वदा प्रकाशते। आत्म अनात्मनोर्मध्ये अत्यन्तं विरुद्धधर्मः भवति। सादृश्यं नैव वर्तते। अधिष्ठानभूतस्य आत्मनः सामान्य विशेष भावाः न सन्ति। तस्मात् आत्मनि अनात्मा न अध्यस्यते। पुनश्च अनात्मनि आत्मनः अपि अध्यासः नैव शक्यः, यस्मात् अनात्मनि आत्मा अध्यस्यते इत्युच्यते। तस्मात् आत्मपदार्थः एव
बाध्यते इति वक्तव्यम्। अनात्मपदार्थस्तु स्वरूपतः एव बाधितः, आत्मा च आरोपितः इति कारणात् बाध्यते। इत्थञ्च आत्मा च अनात्मा च उभौ बाधितौ इत्यतः सर्वशून्यप्रसङ्गः। इत्येवम् आत्मनि अनात्मपदार्थस्य आरोपो वा अनात्मनि आत्मपदार्थस्य आरोपो वा न युज्यते इति पूर्वपक्षं कृत्वा तत्र प्रकारकथनेन तत्समाधानम् उक्तम्। यदा आत्मनि अनात्मनः अध्यासो भवति तदा स्वरूपतः एव आत्मनः अध्यासो भवति इति अंगीक्रियते। यदा आत्मनि अनात्मनः अध्यासः स्वरूपतः भवति, अनात्मनि आत्मनः यदा अध्यासो भवति सः संसर्गतः भवति इत्युच्यते। तर्हि आत्मपदार्थस्य सम्बन्धः केवलम् अनात्मपदार्थे आरोप्यते, न तु आत्मैव स्वरूपतः तत्र आरोप्यते। तस्माद् आत्मा नैव बाध्यते, अतः शून्यवाद प्रसंगोऽपि नास्ति। एवं इतरेतर अध्यासः वक्तव्यः। यतः इतरेतर अध्यास प्रतीतिः अस्माकमस्ति। अस्माकम् अनुभवे इतरेतर अध्यास प्रतीतिरस्ति इत्यतः अन्योन्य अध्यासः इतरेतर अध्यासः वक्तव्यः एव इति कृत्वा अत्र समाधानमपि विहितं। तत्र श्रुति प्रमाणमपि तत्र प्रदर्शितं। योऽयं विज्ञानमयः प्राणेषु हृद्यन्तर्ज्योतिः पुरुषः इत्यादिना बहूनि श्रुतिवाक्यानि प्रदर्शितानि। अन्ते तत्र युक्तयः अपि प्रदर्शिताः। आत्मानात्मनोर्मध्ये तत्र अभ्यासः भवति इत्यत्र तत्र एकः विषयः वक्तव्यः। तदेकम् उक्त्वा अहं प्रायः समापयामि, समयः सञ्जातः। बहवः विषयाः वर्तन्ते। आत्मनि वा अनात्मनि वा आत्मनः यदा भवति अध्यासः सः वस्तुतः स्मृतिरूपः भवतु इत्यपि आक्षेपः कृतः। स्मृतित्वेन तस्य प्रतीतिः नास्ति इति कृत्वा तत् खण्डितम्। यदि स्मृतिः भवेत् अहं रजतं स्मरामि इति स्मरणाकारेणैव सा प्रतीतिः भवेत्, किन्तु अहं रजतं साक्षात् करोमि इतिवत् अहं स्थूलः अहं काणः इत्येवं रूपेण साक्षात् आत्मनात्मनोर्मध्ये अपरोक्ष प्रतीतिरस्ति, अपरोक्ष रूपेण अवभासते। तस्मात् इयं प्रतीतिः न स्मृतिरूपा। स्मृतौ च भेदग्रहपूर्वकत्वं भवति। इह अध्यासे भेद अग्रहपूर्वकत्वं वर्तते, तस्मात् न स्मृतिः। तर्हि प्रमा भवतु इति चेत् प्रमा नास्ति, यस्मात् सः प्रत्ययः बाध्यते। अधिष्ठान तत्वसाक्षात्कारेण इयं प्रतीतिः बाध्यते। उत्तरवर्ती ज्ञानेन पूर्वत्र उत्पन्ना या प्रतीतिः सा बाध्यते। तत्र युक्तिः अपि अनेकाः युक्तयः अपि प्रदर्शिताः वर्तन्ते। तत्र विकारिणः परिच्छिन्नत्वेन अनात्मत्वापत्तेः इत्यादिना सर्वेषामत्र व्याख्यानं कालवैकल्यात् कर्तुम् अहं न शक्नोमि, क्षम्यताम्। तत्र परमप्रेमा अन्तिमा या युक्तिः
परमप्रेमास्पदत्वेन च तस्य आनन्दरूपत्वात् निर्धर्मक नित्यस्वप्रकाशसुखात्मकः एव आत्मा इति। आत्मा परप्रेम स्वरूपः, परमप्रेमास्पदः आत्मा इति एकः विषयः। परमप्रीतेः विषयः आत्मा, परप्रीति विषयत्वात् परानन्दस्वरूपः आत्मा इत्यपि अन्यत्र प्रकरणग्रन्थेषु अपि उच्यते। अनेके अन्यः अपि अस्त्रे ज्ञानस्य अखण्डत्वमपि अत्रैव उक्तम्। ज्ञानं तिसृषु अपि अवस्थासु सर्वेषु कालेषु अखण्डं वर्तते, उपाधिनां सखण्डं प्रतिभाति, ज्ञानं न भिद्यते, उपाधिपरामर्शमन्तरा अविभाव्यमानभेदवत्वात् इति अनुमानप्रयोगः अन्यत्र क्रियते। उपाधि सम्बन्धेनैव ज्ञानस्य भेदः अनुभूयते, घटज्ञानं पटज्ञानम् इति। घटपटादयः उपाधयः घटपटाद्युपाधिसम्बन्धवशात् ज्ञाने सखण्डत्वं प्रतिभाति। वस्तुतस्तु अखण्डज्ञानस्वरूपः परमानन्दस्वरूपः स्वप्रकाशः आत्मा इति तु अन्ते प्रसादितम्। तादृशे अद्वितीये स्वप्रकाशे आत्मनि काचित् भ्रान्तिः भवत्येव। भ्रान्तिः नाम अध्यासः। तादृशस्य अध्यासस्य भ्रान्तेः मूलकारणम् अविद्या। अविद्या च न ज्ञानाभावरूपा किन्तु भावरूपा। भावरूपा अविद्या इत्यपि। तादृश भावरूपायाः अविद्यायाः जगदुपादानत्वमुच्यते, आवरणात्मकत्वमुच्यते, भ्रमोपादानत्वमुच्यते। अतः सा अविद्या भावरूपा, अज्ञानं भावरूपम् इत्यत्र अनेकानि तत्र कारणानि अथवा अनेकाः युक्तयः प्रदर्शिताः। ततश्च अध्यासः अत्र किमर्थं एवञ्च तत्र अध्यासः द्विरूपः, कारणाध्यासः कार्याध्यासः। स्वयं अविद्यापि अध्यासरूपा एव अन्ततो गत्वा। स्वपर अध्यासकारणरूपा अविद्या अध्यासरूपा एव, किन्तु सा कारण अध्यासरूपा इति उच्यते, कारणाध्यासः इति उच्यते। एवञ्च अध्यासः द्विविधः, कारणाध्यासः कार्याध्यासः। कारणाध्यासः नाम अज्ञानमेव। अज्ञानविशिष्ट अथवा अज्ञानोपाधिक आत्मनि अहङ्कारादयः महाभूतपर्यन्ताः देहपर्यन्ताः अनेके पदार्थाः देहेन्द्रियादयः आरोप्यन्ते। ते सर्वे कार्याध्यासरूपेण व्यवह्रियन्ते। कारणाध्यासः अनादिरूपः अनन्तश्च ब्रह्मज्ञानेनैव बाध्यते। कार्याध्यासः सादिः शान्तः। अधिष्ठान ज्ञानेन एव कार्याध्यासः बाध्यते। इत्येते विषयाः अध्यासक्रमनिर्णय प्रसंगे व्याख्याताः। अतः अन्योन्य अध्यासः स्वीकर्तव्यः। अध्यासश्च कारणाध्यासश्च अनादिरूपः। तत्र अध्यासस्य लक्षणमपि उक्तं। यत्र भाष्यकारैः यदुक्तं तदेव लक्षणं पुनः अत्र व्याख्यातं। स्मृतिरूपः परत्र पूर्वदृष्टावभासः इति। पूर्वदृष्टावभासः इति लक्षणं कारणाध्यासे नान्वेति कार्याध्यासे। अतः इदं यद् लक्षणं पूर्णं लक्षणमस्ति तत् कार्याध्यासं मनसि कृत्य प्रोक्तम् इत्यपि प्रपञ्चितं। सत्यानृतमिथुनीकरणमेव सकल अध्यास लक्षणं भवति। सत्यम् अनृतञ्च
मिथुनीकृतम् इव भवति सः तदेव अध्यासलक्षणम् सत्यानृते मिथुनीकृत्य इति यत् भाष्यकारैः लक्षणं प्रोक्तं तदेव लक्षणं सकल अध्यासलक्षणं भवतु इत्यपि अत्र उक्तम् अग्रे अध्यासेन किं संजातम् इति चेत् जीवेश्वरादि भेद भेद व्यवस्था अत्र संजाता इत्युच्यते अतः जीवेश्वरादि व्यवस्था प्रयोजकः भवति अध्यासः एव शुद्धे अद्वितीये आत्मनि यः अध्यासः संजातः अथवा आत्मनात्मनोर्मध्ये यः अध्यासः संजातः तादृश अध्यासः एव प्रयोजकः जीवेश्वरादि विभाग कथनार्थम् इत्थम् अहं वस्तुतः अधिकं समयं स्वीकृतवान् अस्मि अन्येपि बहवः विषयाः सन्ति प्रतिबिम्बवादः आभासवादः अवच्छेदवादः इति चेति अन्ते च प्रतिकर्मव्यवस्था व्याख्यानमुखेन वृत्तिविचारः उक्तः अन्तःकरणस्य वृत्तिः वृत्तयः अन्तःकरणस्य वृत्तिविचारः किमर्थं वृत्त्यपेक्षा किमर्थम् अस्ति इत्यपि अन्तःकरणस्य वृत्तिप्रयोजनं किमस्ति इत्यपि अन्ते व्याख्याय त्वं पदार्थः प्रथमश्लोकेन निर्णीतः इति अत्र अवगम्यते प्रायः अधिकः समयः मया स्वीकृतः अतः अत्रैव अहं विरमामि विस्तरात् एतादृश अवकाशं अत्र प्रदत्तवद्भ्यः सर्वेभ्यः गुरुकुलीय आचार्येभ्यः अहं भूयः कार्तज्ञं धन्यवादान् च समर्पयामि इत्युक्त्वा अत्रैव अहं विरमामि विस्तरात् श्रीगुरुभ्यो नमः हरि ओं तत्सत् इह स्व अत्यमूल्यं समयं दत्वा इह अस्माकम् आह्वानम् उररीकृत्य सिद्धान्तबिन्दुग्रन्थस्य तद्व्याख्यानानां च परिचयं दत्वा विमर्शम् अत्यन्तं सरलतया सरसतया च अस्माकं कृते अवबोधितवन्तः आचार्याः नागराजभट्टाः एतेभ्यः भूरिशः धन्यवादान् वेदविज्ञानगुरुकुलपक्षतः वेदविज्ञानशोधसंस्थानपक्षतः च करोमि एवं श्रोतृगणं प्रति अपि धन्यवादान् समर्पयामि अधुना शान्तिमन्त्रपुरस्सरम् एषः कार्यक्रमः समाप्तिमेति ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तः शान्तः शान्तिः धन्यवादाः सर्वेभ्यः नमांसि।